अगर एक अच्छा महा नपुंसकलिंग बहुवचने यथा सा फलकानि क्रीणाति पायल। सा फलकानि क्रीणाति, सा युतकानि क्रीणाति, सा करांशुकानि क्रीणाति, सा पुस्तकानि क्रीणाति, सा काष्ठानि क्रीणाति, सा साधनानि क्रीणाति, सा वातायनानि क्रीणाति, सा यानानि क्रीणाति, सा व्यजनानि क्रीणाति, सा मोदकानि क्रीणाति, सा फलानि क्रीणाति। ઉપરનામાં અને આ નીચેનામાં બંનેમાં ફેર એ છે કે ઉપરનામાં બધા નામોમાં અણ આવશે, પુષ્પાણી, પત્રાણી, વસ્ત્રાણી, યંત્રાણી, ચક્રાણી, ચિત્રાણી, રૂપ્યકાણી, અને આ બધામાં ન આવશે પલખ। क्रीणाति सा युतक सा करांशु कानी सा पुस्तकानि क्रीणाति सा काष्ठानि क्रीणाति सा साधनानि क्रीणाति सा वातायनानि क्रीणाति सा यानानि क्रीणाति सा व्यजनानि सा मोदकानि क्रीणाति सा फलानि क्रीणाति तेजल सा फलकानि क्रीणाति सा युवकानि युतकानि क्रीणाति सा परांशुकानि क्रीणाति सा पुस्तकानि पुस्तकानि क्रीणाति सा काष्ठानि क्रीणाति सा साधनानि क्रीणाति सा वातायनानि क्रीणाति सा यानानि क्रीणाति सा व्यंजनानि क्रीणाति सा मोदकानि क्रीणाति सा फलानि क्रीणाति क्या बैठा छो? आंखो सगर्मा। चाल रहे? हाँ सर। चीकी सा जी सा फल का सा युतकानि क्रीणाति सा काष्ठानि क्रीणाति सा साधना साधनानि क्रीणाति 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 मुदकानि क्रीणाति जिगीसा जिगीसा, जी हवे तू मात्र हाँ सांभ मात्र तू सांभळ्या करजे, पूछीस नहीं हूं। हाँ, जी अवाज आवतो नहीं एटला माटे कपाय छे। नरेश नरेशा सा फलाने क्रीणाति सा फलकानी युत फलकानी सा फलकानि क्रीणाति सा युतकानि क्रीणाति सा करांशुकानि क्रीणाति सा पुस्तकानि क्रीणाति सा काष्ठानि क्रीणाति सा साधनानि क्रीणाति सा वातायनानि क्रीणाति सा यानानि क्रीणाति सा व्यजनानि क्रीणाति सा मोदकानि क्रीणाति सा फलानि क्रीणाति। फलक અને ફલ બંને જુદા છે। પીના हाँ सर। પીના हाँ सर। सा फलकानि क्रीणाति सा युतकानि क्रीणाति सा करांशुकानि क्रीणाति सा पुस्तकानि क्रीणाति सा काष्ठानि क्रीणाति सा साधनानि क्रीणाति सा वातायनानि क्रीणाति सा यानानि क्रीणाति सा व्यजनानि क्रीणाति सा मोदकानि क्रीणाति सा फलानि क्रीणाति।
पायल, पायल फले, हाँ सर, फल के द्विवचन। हाँ हाँ सा फल के क्रीणाति, सा युत के क्रीणाति, सा करांशु के क्रीणाति, सा पुस्तके क्रीणाति, सा काष्ठे के क्रीणाति, सा साधने क्रीणाति, सा वातायने क्रीणाति, सा याने क्रीणाति, सा व्यजने क्रीणाति, सा मोदके क्रीणाति, सा फले क्रीणाति। तेजल, हाँ तेजल। हाँ सर, सा फले क्रीणाति, सा युतके क्रीणाति, सा करंशुके क्रीणाति, सा पुस्तके क्रीणाति, सा काष्ठे क्रीणाति, सा साधने क्रीणाति, सा वातयाने क्रीणाति, सा याने क्रीणाति, सा व्यजने क्रीणाति, सा मोदके क्रीणाति, सा फले क्रीणाति। नरेशः, सा फलके क्रीणाति, सा युतके क्रीणाति, सा करांशुके क्रीणाति, सा पुस्तके क्रीणाति, सा काष्ठे क्रीणाति, सा साधने क्रीणाति, सा वातायने क्रीणाति, सा याने क्रीणाति, सा व्यजने क्रीणाति, सा मोदके क्रीणाति, सा फले क्रीणाति। पलक, सा फलके क्रीणाति, सा युतके क्रीणाति, सा करंशुके क्रीणाति, सा पुस्तके क्रीणाति, सा काष्ठे क्रीणाति, सा साधने क्रीणाति, सा वातायने क्रीणाति, सा याने क्रीणाति, सा व्यजने क्रीणाति, सा मोदके क्रीणाति, सा फले क्रीणाति। बिना हाँ, सा फलके क्रीणाति, सा युत के क्रीणाति, सा करांशु के क्रीणाति, सा पुस्तके क्रीणाति, सा काष्ठे क्रीणाति, सा साधने क्रीणाति, सा वातायने क्रीणाति, सा याने क्रीणाति, सा व्यजने क्रीणाति, सा मोदके क्रीणाति, सा फले क्रीणाति। पायल, हाँ, सा फलकम क्रीणाति, सा युतकम क्रीणाति, सा करांशुकम क्रीणाति, सा पुस्तकम क्रीणाति, सा काष्ठम क्रीणाति, सा साधनम क्रीणाति, सा वातायनम क्रीणाति, सा यानम क्रीणाति, सा व्यजनम क्रीणाति, सा मोदकम क्रीणाति, सा फलम क्रीणाति। तेजल, सा फलकम क्रीणाति, सा युतकम क्रीणाति, सा करंशुकम क्रीणाति, सा पुस्तकम क्रीणाति, सा काष्ठम क्रीणाति, सा साधनम क्रीणाति, सा वातायनम क्रीणाति, सा यानम क्रीणाति, सा व्यजनम क्रीणाति, सा मोदकम क्रीणाति, सा फलम क्रीणाति। नरेशः, सा फलकम क्रीणाति, सा युतकम क्रीणाति, सा करांशुकम क्रीणाति, सा पुस्तकम क्रीणाति, सा काष्ठम क्रीणाति, सा साधनम क्रीणाति, सा वातायनम क्रीणाति, सा यानम क्रीणाति, सा व्यजनम क्रीणाति, सा मोदकम क्रीणाति, सा फलम क्रीणाति। पलक, सा फलकम क्रीणाति, सा युतकम क्रीणाति, सा करंशुकम क्रीणाति, सा पुस्तकम क्रीणाति, सा काष्ठम क्रीणाति, सा साधनम क्रीणाति, सा यानम क्रीणाति, सा व्यजनम क्रीणाति, सा मोदकम क्रीणाति, सा फलम क्रीणाति। बिना हाँ, सा फलकम क्रीणाति, सा युतकम क्रीणाति, सा करांशुकम क्रीणाति, सा पुस्तकम क्रीणाति, सा काष्ठम क्रीणाति, सा साधनम क्रीणाति, सा वातायनम क्रीणाति, सा यानम क्रीणाति, सा व्यजनम क्रीणाति, सा मोदकम क्रीणाति, सा फलम क्रीणाति। पीनाते फलकानि। अरे बिना बिना बोली तो वाना हाँ सर,
फलकानि क्रीणन्ति ते युतकानि क्रीणन्ति ते करा स्पेलिंग छे सा हाँ सर ते ते फलकानि क्रीणीतः ते युतकानि क्रीणीतः ते करांशुकानि क्रीणीतः ते पुस्तकानि क्रीणीतः ते काष्ठानि क्रीणीतः ते साधनानि क्रीणीतः ते वातायनानि क्रीणीतः ते यानानि क्रीणीतः ते व्यजनानि क्रीणीतः ते मोदकानि क्रीणीतः ते फलानि क्रीणीतः ते फलानि क्रीणीतः ते युतकानि क्रीणीतः ते करांशुकानि क्रीणीतः ते पुस्तकानि क्रीणीतः ते काष्ठानि क्रीणीतः ते साधनानि क्रीणीतः ते वातायनानि क्रीणीतः ते यानानि क्रीणीतः ते व्यजनानि क्रीणीतः ते मोदकानि क्रीणीतः ते फलकानि फलानि क्रीणीतः नरेशः सा फलकानि क्रीणीतः ते सा ते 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 फलकानि क्रीणीतः ते युतकानि क्रीणीतः ते करांशुकानि क्रीणीतः ते पुस्तकानि क्रीणीतः ते काष्ठानि क्रीणीतः ते साधनानि क्रीणीतः ते वातायनानि क्रीणीतः ते यानानि क्रीणीतः ते व्यजनानि क्रीणीतः ते मोदकानि क्रीणीतः ते फलानि क्रीणीतः पलक ते फलानि क्रीणीतः ते युतकानि ते करांशुकानि क्रीणीतः ते पुस्तकानि क्रीणीतः ते काष्ठानि क्रीणीतः ते साधनानि क्रीणीतः ते वातायनानि क्रीणीतः ते यानानि क्रीणीतः ते व्यजनानि क्रीणीतः ते मोदकानि क्रीणीतः ते फलानि क्रीणीतः हायर सर मने कीधु हाय हाँ ते फलकानि क्रीणीतः ते युतकानि क्रीणीतः ते करांशुकानि क्रीणीतः ते पुस्तकानि क्रीणीतः ते काष्ठानि क्रीणीतः ते साधनानि क्रीणीतः ते वातायनानि क्रीणीतः ते यानानि क्रीणीतः ते व्यजनानि क्रीणीतः ते मोदकानि क्रीणीतः ते फलानि क्रीणीतः आयल फलके ते हाँ ते फलके क्रीणीतः ते युतके क्रीणीतः ते करांशुके क्रीणीतः ते पुस्तके क्रीणीतः ते काष्ठे क्रीणीतः ते साधने क्रीणीतः ते वातायने क्रीणीतः ते याने क्रीणीतः ते व्यजने क्रीणीतः ते मोदके क्रीणीतः ते फले क्रीणीतः सेजल ते फलके क्रीणीतः ते युतके क्रीणीतः ते करांशुके क्रीणीतः ते पुस्तके क्रीणीतः ते काष्ठे क्रीणीतः ते साधने क्रीणीतः ते वातयने क्रीणीतः ते याने क्रीणीतः ते व्यजने क्रीणीतः ते मोदके क्रीणीतः ते फले क्रीणीतः नरेशः ते फलके क्रीणीतः ते युतके क्रीणीतः ते करांशुके क्रीणीतः ते पुस्तके क्रीणीतः ते काष्ठे क्रीणीतः ते साधने क्रीणीतः ते वातायने क्रीणीतः ते याने क्रीणीतः ते व्यजने क्रीणीतः ते मुदके क्रीणीतः ते फले क्रीणीतः पलक ते फलके क्रीणीतः ते युतके क्रीणीतः ते करांशुके क्रीणीतः ते पुस्तके क्रीणीतः ते काष्ठे साधने क्रीणीतः ते वातायने क्रीणीतः ते याने व्यजने क्रीणीतः के क्रीणीतः ते फल पीना हाँ ते फलके क्रीणीतः ते युतके क्रीणीतः ते करांशुके क्रीणीतः
ते पुस्तके क्रीणीतः, ते काष्ठे क्रीणीतः, ते साधने क्रीणीतः, ते वातायने क्रीणीतः, ते याने क्रीणीतः, ते व्यजने क्रीणीतः, ते मोदके क्रीणीतः, ते फले क्रीणीतः। पायल हाँ, ते फलकम क्रीणीतः, ते युतकम क्रीणीतः, ते करांशुकम क्रीणीतः, ते पुस्तकम क्रीणीतः, ते काष्ठम क्रीणीतः, ते साधनम क्रीणीतः, ते वातायनम क्रीणीतः, ते यानम क्रीणीतः, ते व्यजनम क्रीणीतः, ते मोदकम क्रीणीतः, ते फलम क्रीणीतः। सेजल ते फलकम क्रीणीतः, ते युतकम क्रीणीतः, ते करांशुकम क्रीणीतः, ते पुस्तकम क्रीणीतः, ते काष्ठम क्रीणीतः, ते साधनम क्रीणीतः, ते वातायनम क्रीणीतः, ते यानम क्रीणीतः, ते व्यजनम क्रीणीतः, ते मोदकम क्रीणीतः, ते फलम क्रीणीतः। नरेशा ते फलकम क्रीणीतः, ते युतकम क्रीणीतः, ते करांशुकम क्रीणीतः, ते पुस्तकम क्रीणीतः, ते काष्ठम क्रीणीतः, ते साधनम क्रीणीतः, ते वातायनम क्रीणीतः, ते यानम क्रीणीतः, ते व्यजनम क्रीणीतः, ते मोदकम क्रीणीतः, ते फलम क्रीणीतः। पलक ते फलकम क्रीणीतः, ते युतकम क्रीणीतः, ते करांशुकम क्रीणीतः, ते पुस्तकम क्रीणीतः, ते काष्ठम क्रीणीतः, ते साधनम क्रीणीतः, ते वातायनम क्रीणीतः, ते यानम क्रीणीतः, ते व्यजनम क्रीणीतः, ते मोदकम क्रीणीतः, ते फलम क्रीणीतः। पीला हाँ, ते फलकम क्रीणीतः, ते युतकम क्रीणीतः, ते करांशुकम क्रीणीतः, ते पुस्तकम क्रीणीतः, ते काष्ठम क्रीणीतः, ते साधनम क्रीणीतः, ते वातायनम क्रीणीतः, ते यानम क्रीणीतः, ते व्यजनम क्रीणीतः, ते मोदकम क्रीणीतः, ते फलम क्रीणीतः। पायल ताहा हाँ सर, ना क्रीणन्ति तहा युतकानि क्रीणन्ति, तहा करांशुकानि क्रीणन्ति, तहा पुस्तकानि क्रीणन्ति, तहा काष्ठानि क्रीणन्ति, तहा साधनानि क्रीणन्ति, तहा वातायनानि क्रीणन्ति, तहा यानानि क्रीणन्ति, तहा व्यजनानि क्रीणन्ति, तहा मुदकानि क्रीणन्ति, तहा फलानि क्रीणन्ति। सेजल ताहा फलकानि क्रीणन्ति, ताहा युतकानि क्रीणन्ति, ताहा करांशुकानि क्रीणन्ति, ताहा पुस्तकानि क्रीणन्ति, ताहा काष्ठानि क्रीणन्ति, ताहा साधनानि क्रीणन्ति, ताहा वातयानानि क्रीणन्ति, ताहा यानानि क्रीणन्ति, ताहा व्यजनानि क्रीणन्ति, ताहा मोदकानि क्रीणन्ति, ताहा फलानि क्रीणन्ति। नरेशः ताहा फलकानि क्रीणन्ति, ताहा युतकानि क्रीणन्ति, ताहा परांशुकानि क्रीणन्ति, ताहा पुस्तकानि क्रीणन्ति, ताहा काष्ठानि क्रीणन्ति, ताहा साधनानि क्रीणन्ति, ताहा वातायनानि क्रीणन्ति, ताहा यानानि क्रीणन्ति, ताहा व्यजनानि क्रीणन्ति, ताहा मोदकानि क्रीणन्ति, ताहा फलानि क्रीणन्ति। अलग ताहा फलकानि क्रीणन्ति, ताहा युतकानि क्रीणन्ति, ताहा करांशुकानि क्रीणन्ति, ताहा पुस्तकानि क्रीणन्ति, ताहा काष्ठानि क्रीणन्ति, ताहा साधनानि क्रीणन्ति, ताहा वातायनानि क्रीणन्ति, ताहा यानानि क्रीणन्ति, ताहा व्यजनानि क्रीणन्ति, ताहा मोदकानि क्रीणन्ति, ताहा फलानि क्रीणन्ति। बिना हाँ सर, ताहा फलकानि क्रीणन्ति, ताहा युतकानि क्रीणन्ति, ताहा करांशुकानि क्रीणन्ति, ताहा पुस्तकानि क्रीणन्ति, ताहा काष्ठानि क्रीणन्ति, ताहा साधनानि क्रीणन्ति,
ताहा वातायनानि क्रीणन्ति ताहा यानानि क्रीणन्ति ताहा व्यजनानि क्रीणन्ति ताहा मोदकानि क्रीणन्ति ताहा फलानि क्रीणन्ति। पायल ताहा फलके ताहा फलके क्रीणन्ति ताहा युतके क्रीणन्ति ताहा करांशुके क्रीणन्ति ताहा पुस्तके क्रीणन्ति ताहा काष्ठे क्रीणन्ति ताहा साधने क्रीणन्ति ताहा वातायने क्रीणन्ति ताहा याने क्रीणन्ति ताहा व्यजने क्रीणन्ति ताहा मोदके क्रीणन्ति ताहा फले क्रीणन्ति। सेजल ताहा फलके क्रीणन्ति ताहा युतके क्रीणन्ति ताहा करंशुके क्रीणन्ति ताहा पुस्तके क्रीणन्ति ताहा काष्ठे क्रीणन्ति ताहा साधने क्रीणन्ति ताहा वातयाने क्रीणन्ति ताहा याने क्रीणन्ति ताहा व्यजनाने क्रीणन्ति ताहा मोदके क्रीणन्ति ताहा फले क्रीणन्ति। पलक ताहा फलके क्रीणन्ति ताहा युतके क्रीणन्ति ताहा करंशुके क्रीणन्ति ताहा पुस्तके क्रीणन्ति ताहा काष्ठे क्रीणन्ति ताहा साधने क्रीणन्ति ताहा वातायने क्रीणन्ति क्रीणन्ति ताहा व्यजने क्रीणन्ति ताहा मोदके क्रीणन्ति ताहा फले। पीना हसे ताहा फलके क्रीणन्ति ताहा युतके क्रीणन्ति ताहा करंशुके क्रीणन्ति ताहा पुस्तके क्रीणन्ति ताहा काष्ठे क्रीणन्ति ताहा साधने क्रीणन्ति ताहा वातायने क्रीणन्ति ताहा याने क्रीणन्ति ताहा व्यजने क्रीणन्ति ताहा मोदके क्रीणन्ति ताहा फले क्रीणन्ति। पायल एक वचन है। ताहा फलकम क्रीणन्ति ताहा युतकम क्रीणन्ति ताहा करांशुकम क्रीणन्ति ताहा पुस्तकम क्रीणन्ति ताहा काष्ठम क्रीणन्ति ताहा साधनम क्रीणन्ति ताहा वातायनम क्रीणन्ति ताहा यानम क्रीणन्ति ताहा व्यजनम क्रीणन्ति ताहा मोदकम क्रीणन्ति ताहा फलम क्रीणन्ति। ताहा फलकम क्रीणन्ति ताहा युतकम क्रीणन्ति ताहा करांशुकम क्रीणन्ति ताहा पुस्तकम क्रीणन्ति ताहा काष्ठम क्रीणन्ति ताहा साधनम क्रीणन्ति ताहा वातायनम क्रीणन्ति ताहा यानम क्रीणन्ति ताहा व्यजनम क्रीणन्ति ताहा मोदकम क्रीणन्ति ताहा फलम क्रीणन्ति। नरेश ताहा फलकम क्रीणन्ति ताहा युतकम क्रीणन्ति ताहा करांशुकम क्रीणन्ति ताहा पुस्तकम क्रीणन्ति ताहा काष्ठम क्रीणन्ति ताहा साधनम क्रीणन्ति ताहा वातायनम क्रीणन्ति ताहा यानम क्रीणन्ति ताहा व्यजनम क्रीणन्ति ताहा मोदकम क्रीणन्ति ताहा फलम क्रीणन्ति। पलक फलकं क्रीणन्ति ताहा युतकं क्रीणन्ति ताहा करांशुकं क्रीणन्ति ताहा पुस्तकं काष्ठं क्रीणन्ति ताहा साधनं क्रीणन्ति ताहा वातायनं क्रीणन्ति ताहा यानं क्रीणन्ति ताहा व्यजनं क्रीणन्ति ताहा मोदकं क्रीणन्ति ताहा फलं क्रीणन्ति। पीना ताहा फलकं क्रीणन्ति ताहा युतकं क्रीणन्ति ताहा करांशुकं क्रीणन्ति ताहा पुस्तकं क्रीणन्ति ताहा काष्ठं क्रीणन्ति ताहा साधनं क्रीणन्ति ताहा वातायनं क्रीणन्ति ताहा यानं क्रीणन्ति ताहा व्यजनं क्रीणन्ति ताहा मोदकं क्रीणन्ति ताहा फलं क्रीणन्ति। पायल हाँ सर। त्वं त्वं फलकानि हाँ, त्वं फलकानि क्रीणासि त्वं युतकानि क्रीणासि त्वं करांशुकानि क्रीणासि त्वं पुस्तकानि क्रीणासि त्वं काष्ठानि क्रीणासि त्वं साधनानि क्रीणासि त्वं वातायनानि क्रीणासि त्वं यानानि क्रीणासि त्वं व्यजनानि क्रीणासि त्वं मोदकानि क्रीणासि त्वं फलानि क्रीणासि। त्वं फलानि
त्वं फलक फलकानि क्रीणासि फलकानि क्रीणासि त्वं युतकानि क्रीणासि त्वं करांशुकानि क्रीणासि त्वं पुस्तकानि क्रीणासि त्वं काष्ठानि क्रीणासि त्वं साधनानि क्रीणासि त्वं वातयानानि क्रीणासि त्वं यानानि क्रीणासि त्वं व्यजनानि क्रीणासि त्वं मोदकानि क्रीणासि त्वं फलानि क्रीणासि। वातायनानि नरेश त्वं वातायनानि क्रीणासि त्वं त्वं फलकानि क्रीणासि त्वं युतकानि क्रीणासि त्वं करांशुकानि क्रीणासि त्वं पुस्तकानि क्रीणासि त्वं काष्ठानि क्रीणासि त्वं साधनानि क्रीणासि त्वं वातायनानि क्रीणासि त्वं यानानि क्रीणासि त्वं व्यजनानि क्रीणासि त्वं मोदकानि क्रीणासि त्वं फलानि क्रीणासि। अलग त्वं फलकानि क्रीणासि त्वं युतकानि क्रीणासि त्वं करांशुकानि क्रीणासि त्वं पुस्तकानि क्रीणासि त्वं काष्ठानि क्रीणासि त्वं साधनानि क्रीणासि त्वं वातायनानि क्रीणासि त्वं यानानि क्रीणासि त्वं व्यजनानि क्रीणासि त्वं मोदकानि क्रीणासि त्वं फलानि क्रीणासि। त्वं फलकानि क्रीणासि त्वं युतकानि क्रीणासि त्वं करांशुकानि क्रीणासि त्वं पुस्तकानि क्रीणासि त्वं काष्ठानि क्रीणासि त्वं साधनानि क्रीणासि त्वं वातायनानि क्रीणासि त्वं यानानि क्रीणासि त्वं व्यजनानि क्रीणासि त्वं मोदकानि क्रीणासि त्वं फलानि क्रीणासि। पायल फलके त्वं फलके क्रीणासि त्वं युतके क्रीणासि त्वं करांशुके क्रीणासि त्वं पुस्तके क्रीणासि त्वं काष्ठे क्रीणासि त्वं साधने क्रीणासि त्वं वातायने क्रीणासि त्वं याने क्रीणासि त्वं व्यजने क्रीणासि त्वं मोदके क्रीणासि त्वं फले क्रीणासि। सेजल त्वं फलके क्रीणासि त्वं युतके क्रीणासि त्वं करांशुके क्रीणासि त्वं पुस्तके क्रीणासि त्वं काष्ठे क्रीणासि त्वं साधने क्रीणासि त्वं वातायने क्रीणासि त्वं याने क्रीणासि त्वं व्यजने क्रीणासि त्वं मोदके क्रीणासि त्वं फले क्रीणासि। नरेशः त्वं फलके क्रीणासि त्वं युतके क्रीणासि त्वं करांशुके क्रीणासि त्वं पुस्तके क्रीणासि त्वं काष्ठे क्रीणासि त्वं साधने क्रीणासि त्वं वातायने क्रीणासि त्वं याने क्रीणासि त्वं व्यजने क्रीणासि त्वं मोदके क्रीणासि त्वं फले क्रीणासि। अलग त्वं फलके क्रीणासि त्वं युतके क्रीणासि त्वं करांशुके क्रीणासि त्वं पुस्तके क्रीणासि त्वं काष्ठे क्रीणासि त्वं साधने क्रीणासि त्वं वातायने क्रीणासि त्वं व्याने क्रीणासि त्वं व्यजने क्रीणासि त्वं मोदके क्रीणासि त्वं फले क्रीणासि। त्वं फलके क्रीणासि त्वं युतके क्रीणासि त्वं करांशुके क्रीणासि त्वं पुस्तके क्रीणासि त्वं काष्ठे क्रीणासि त्वं साधने क्रीणासि त्वं वातायने क्रीणासि त्वं याने क्रीणासि त्वं व्यजने क्रीणासि त्वं मोदके क्रीणासि त्वं फले क्रीणासि। पायल त्वं फलकं क्रीणासि त्वं युतकं क्रीणासि त्वं करांशुकं क्रीणासि त्वं पुस्तकं क्रीणासि त्वं काष्ठं क्रीणासि त्वं साधनं क्रीणासि त्वं वातायनं क्रीणासि त्वं यानं क्रीणासि त्वं व्यजनं क्रीणासि त्वं मोदकं क्रीणासि त्वं फलं क्रीणासि। सेजल त्वं फलकं क्रीणासि त्वं युतकं क्रीणासि त्वं करांशुकं क्रीणासि त्वं पुस्तकं क्रीणासि त्वं काष्ठं क्रीणासि त्वं साधनं क्रीणासि त्वं वातायनं क्रीणासि त्वं यानं क्रीणासि त्वं व्यजनं क्रीणासि त्वं मोदकं क्रीणासि त्वं फलं क्रीणासि।
नरेशः। त्वं फलकं क्रीणासि, त्वं युतकं क्रीणासि, त्वं परांशुकं क्रीणासि, त्वं पुस्तकं क्रीणासि, त्वं काष्ठं क्रीणासि, त्वं साधनं क्रीणासि, त्वं वातायनं क्रीणासि, त्वं यानं क्रीणासि, त्वं व्यजनं क्रीणासि, त्वं मोदकं क्रीणासि, त्वं फलं क्रीणासि। पलक। त्वं फलकं क्रीणासि, त्वं युतकं क्रीणासि, त्वं करांशुकं क्रीणासि, त्वं पुस्तकं क्रीणासि, त्वं काष्ठं क्रीणासि, त्वं साधनं क्रीणासि, त्वं वातायनं क्रीणासि, त्वं यानं क्रीणासि, त्वं व्यजनं क्रीणासि, त्वं मोदकं क्रीणासि, त्वं फलं क्रीणासि। त्वं फलकं क्रीणासि, त्वं युतकं क्रीणासि, त्वं करांशुकं क्रीणासि, त्वं पुस्तकं क्रीणासि, त्वं काष्ठं क्रीणासि, त्वं साधनं क्रीणासि, त्वं वातायनं क्रीणासि, त्वं यानं क्रीणासि, त्वं व्यजनं क्रीणासि, त्वं मोदकं क्रीणासि, त्वं फलं क्रीणासि। पायल युवां फलकाने। हाँ सर। युवाम फलकानि क्रीणीतः, युवाम युतकानि क्रीणीतः, युवाम करांशुकानि क्रीणीतः, युवाम पुस्तकानि क्रीणीतः, युवाम काष्ठानि क्रीणीतः, युवाम साधनानि क्रीणीतः, युवाम वातायनानि क्रीणीतः, युवाम यानानि क्रीणीतः, युवाम व्यजनानि क्रीणीतः, युवाम मोदकानि क्रीणीतः, युवाम फलानि क्रीणीतः। युवां फलकानि क्रीणीतः, युवां युतकानि क्रीणीतः, युवां करांशुकानि क्रीणीतः, युवां पुस्तकानि क्रीणीतः, युवां काष्ठानि क्रीणीतः, युवां साधनानि क्रीणीतः, युवां वातायनानि क्रीणीतः, युवां यानानि क्रीणीतः, युवां व्यजनानि क्रीणीतः, युवां मोदकानि क्रीणीतः, युवां फलानि क्रीणीतः। नरेशः। युवां फलकानि क्रीणीतः, युवां युतकानि क्रीणीतः, युवां करांशुकानि क्रीणीतः, युवां पुस्तकानि क्रीणीतः, युवां काष्ठानि क्रीणीतः, युवां साधनानि क्रीणीतः, युवां वातयानानि क्रीणीतः, युवां यानानि क्रीणीतः, युवां व्यजनानि क्रीणीतः, युवां मोदकानि क्रीणीतः, युवां फलानि क्रीणीतः। पलक। युवां फलकानि क्रीणीतः, युवां युतकानि क्रीणीतः, युवां करांशुकानि क्रीणीतः, युवां पुस्तकानि क्रीणीतः, युवां काष्ठानि क्रीणीतः, युवां साधनानि क्रीणीतः, युवां वातायनानि क्रीणीतः, युवां यानानि क्रीणीतः, युवां व्यजनानि क्रीणीतः, युवां मोदकानि क्रीणीतः, युवां फलकानि। युवां फलकानि क्रीणीतः, युवां युतकानि क्रीणीतः, युवां करांशुकानि क्रीणीतः, युवां पुस्तकानि क्रीणीतः, युवां काष्ठानि क्रीणीतः, युवां साधनानि क्रीणीतः, युवां वातायनानि क्रीणीतः, युवां यानानि क्रीणीतः, युवां व्यजनानि क्रीणीतः, युवां मोदकानि क्रीणीतः, युवां फलानि क्रीणीतः। पायल। युवां फलके क्रीणीतः, युवां युतके क्रीणीतः, युवां करांशुके क्रीणीतः, युवां पुस्तके क्रीणीतः, युवां काष्ठे क्रीणीतः, युवां साधने क्रीणीतः, युवां वातायने क्रीणीतः, युवां याने क्रीणीतः, युवां व्यजने क्रीणीतः, युवां मोदके क्रीणीतः, युवां फले क्रीणीतः। युवां फलके क्रीणीतः, युवां युतके क्रीणीतः, युवां करांशुके क्रीणीतः, युवां पुस्तके क्रीणीतः, युवां काष्ठे क्रीणीतः, युवां साधने क्रीणीतः, युवां वातायने क्रीणीतः, युवां
यानी क्रीणीत हयुवां व्यजनी क्रीणीत हयुवां मोदकी क्रीणीत हयुवां फली क्रीणीत ह नरेशः युवाम फलके क्रीणीतः युवाम युतके क्रीणीतः युवाम करांशुके क्रीणीतः युवाम पुस्तके क्रीणीतः युवाम काष्ठे क्रीणीतः युवाम साधने क्रीणीतः युवाम वातायने क्रीणीतः युवाम याने क्रीणीतः युवाम व्यजने क्रीणीतः युवाम मोदके क्रीणीतः युवाम फले क्रीणीतः फलक युवाम फलके क्रीणीतः युवाम युतके क्रीणीतः युवाम करांशुके क्रीणीतः युवाम पुस्तके क्रीणीतः युवाम काष्ठे क्रीणीतः युवाम साधने क्रीणीतः युवाम वातायने क्रीणीतः युवाम याने क्रीणीतः युवाम व्यजने क्रीणीतः युवाम मोदके क्रीणीतः युवाम फले क्रीणीतः युवाम फलके क्रीणीतः युवाम युतके क्रीणीतः युवाम करांशुके क्रीणीतः युवाम पुस्तके क्रीणीतः युवाम काष्ठे क्रीणीतः युवाम साधने क्रीणीतः युवाम वातायने क्रीणीतः युवाम याने क्रीणीतः युवाम व्यजने क्रीणीतः युवाम मोदके क्रीणीतः युवाम फले क्रीणीतः युवाम फलकम क्रीणीतः युवाम युतकम क्रीणीतः युवाम करांशुकम क्रीणीतः युवाम पुस्तकम क्रीणीतः युवाम काष्ठम क्रीणीतः युवाम साधनम क्रीणीतः युवाम वातायनम क्रीणीतः युवाम यानम क्रीणीतः युवाम व्यजनम क्रीणीतः युवाम मोदकम क्रीणीतः युवाम फलम क्रीणीतः सेजल युवाम फलकम क्रीणीतः युवाम युतकम क्रीणीतः युवाम करांशुकम क्रीणीतः युवाम पुस्तकम क्रीणीतः युवाम काष्ठम क्रीणीतः युवाम साधनम क्रीणीतः युवाम वातायनम क्रीणीतः युवाम यानम क्रीणीतः युवाम व्यजनम क्रीणीतः युवाम मोदकम क्रीणीतः युवाम फलम क्रीणीतः नरेशः युवाम फलकम क्रीणीतः युवाम युतकम क्रीणीतः युवाम करांशुकम क्रीणीतः युवाम पुस्तकम क्रीणीतः युवाम काष्ठम क्रीणीतः युवाम साधनम क्रीणीतः युवाम वातायनम क्रीणीतः युवाम यानम क्रीणीतः युवाम व्यजनम क्रीणीतः युवाम मोदकम क्रीणीतः युवाम फलम क्रीणीतः फलक युवाम फलकम क्रीणीतः युवाम युतकम क्रीणीतः युवाम करांशुकम क्रीणीतः युवाम पुस्तकम क्रीणीतः युवाम काष्ठम क्रीणीतः युवाम साधनम क्रीणीतः युवाम वातायनम क्रीणीतः युवाम यानम क्रीणीतः युवाम व्यजनम क्रीणीतः युवाम मोदकम क्रीणीतः युवाम फलक न फलम क्रीणीतः हसे युवाम फलकम क्रीणीतः युवाम युतकम क्रीणीतः युवाम करांशुकम क्रीणीतः युवाम पुस्तकम क्रीणीतः युवाम काष्ठम क्रीणीतः युवाम साधनम क्रीणीतः युवाम वातायनम क्रीणीतः युवाम यानम क्रीणीतः युवाम व्यजनम क्रीणीतः युवाम मोदकम क्रीणीतः युवाम फलम क्रीणीतः पायल हाँ सर यू यम फलकाने सर त्रणे साथे ले लू हाँ यूयम फलकानी क्रीणीथ यूयम फलके क्रीणीथ यूयम फलकम क्रीणीथ यूयम युतकानी क्रीणीथ यूयम युतके क्रीणीथ यूयम युतकम क्रीणीथ यूयम करांशुकानी क्रीणीथ यूयम करांशुके क्रीणीथ यूयम करांशुकम क्रीणीथ यूयम पुस्तकानी क्रीणीथ यूयम पुस्तके क्रीणीथ यूयम पुस्तकम क्रीणीथ यूयम काष्ठानी क्रीणीथ यूयम काष्ठे क्रीणीथ यूयम काष्ठानी ना काष्ठम क्रीणीथ यूयम साधनानी क्रीणीथ यूयम साधने क्रीणीथ यूयम साधनम क्रीणीथ यूयम वातायनानी क्रीणीथ यूयम वातायने क्रीणीथ यूयम वातायनम क्रीणीथ यूयम यानानी क्रीणीथ यूयम याने क्रीणीथ यूयम यानम क्रीणीथ
यूयम व्यजनानि क्रीणीथ यूयम व्यजने क्रीणीथ यूयम व्यजनम क्रीणीथ यूयम मोदकानि क्रीणीथ यूयम मोदके क्रीणीथ यूयम मोदकम क्रीणीथ यूयम फलानि क्रीणीथ यूयम फले क्रीणीथ यूयम फलम क्रीणीथ हेजल यूयम फलकानि क्रीणीथ यूयम फलके क्रीणीथ यूयम फलकम क्रीणीथ यूयम युतकानि क्रीणीथ यूयम युतके क्रीणीथ यूयम युतकम क्रीणीथ यूयम करांशुकानि क्रीणीथ यूयम करांशुके क्रीणीथ यूयम करांशुकम क्रीणीथ यूयम पुस्तकानि क्रीणीथ यूयम पुस्तके क्रीणीथ यूयम पुस्तकम क्रीणीथ यूयम काष्ठानि क्रीणीथ यूयम काष्ठे क्रीणीथ यूयम काष्ठम क्रीणीथ यूयम साधनानि क्रीणीथ यूयम साधने क्रीणीथ यूयम साधनम क्रीणीथ यूयम वातायनानि क्रीणीथ यूयम वातायने क्रीणीथ यूयम वातायनम क्रीणीथ यूयम यूयम यानामि क्रीणीथ यूयम याने क्रीणीथ यूयम यूयम यानानि क्रीणीथ यूयम याने क्रीणीथ यूयम यानम क्रीणीथ यूयम व्यजनानि क्रीणीथ यूयम व्यजने क्रीणीथ यूयम व्यजनम क्रीणीथ यूयम मोदकानि क्रीणीथ यूयम मोदके क्रीणीथ यूयम मोदकम क्रीणीथ यूयम फलानि क्रीणीथ यूयम फले क्रीणीथ यूयम फलकम फलम क्रीणीथ नरेशः यूयम फलकानि क्रीणीथ यूयम फलके क्रीणीथ यूयम फलकम क्रीणीथ यूयम युतकानि क्रीणीथ यूयम युतके क्रीणीथ यूयम युतकम क्रीणीथ यूयम करांशुकानि क्रीणीथ यूयम करांशुके क्रीणीथ यूयम करांशुकम क्रीणीथ यूयम पुस्तकानि क्रीणीथ यूयम पुस्तके क्रीणीथ यूयम पुस्तकम क्रीणीथ यूयम काष्ठानि क्रीणीथ यूयम काष्ठे क्रीणीथ यूयम काष्ठम क्रीणीथ यूयम साधनानि क्रीणीथ यूयम साधने क्रीणीथ यूयम साधनम क्रीणीथ यूयम वातायनानि क्रीणीथ यूयम वातायने क्रीणीथ यूयम वातायनम क्रीणीथ यूयम यानानि क्रीणीथ यूयम याने क्रीणीथ यूयम यानम क्रीणीथ यूयम व्यजनानि क्रीणीथ यूयम व्यजने क्रीणीथ यूयम व्यजनम क्रीणीथ यूयम मोदकानि क्रीणीथ यूयम मोदके क्रीणीथ यूयम मोदकम क्रीणीथ यूयम फलानि क्रीणीथ यूयम फले क्रीणीथ यूयम फलक फलम क्रीणीथ हाँ सर यूयम फलकानि क्रीणीथ यूयम फलके क्रीणीथ यूयम फलकम क्रीणीथ यूयम युतकानि क्रीणीथ यूयम युतके क्रीणीथ यूयम युतकम क्रीणीथ यूयम करांशुकानि क्रीणीथ यूयम करांशुके क्रीणीथ यूयम करांशुकम क्रीणीथ यूयम पुस्तकानि क्रीणीथ यूयम पुस्तके क्रीणीथ यूयम पुस्तकम क्रीणीथ यूयम काष्ठानि क्रीणीथ यूयम काष्ठे क्रीणीथ यूयम काष्ठम क्रीणीथ यूयम साधनानि क्रीणीथ यूयम साधने क्रीणीथ यूयम साधनम क्रीणीथ यूयम वातायनानि क्रीणीथ यूयम वातायने क्रीणीथ यूयम वातायनम क्रीणीथ यूयम यानानि क्रीणीथ यूयम याने क्रीणीथ यूयम यानम क्रीणीथ यूयम व्यजनानि क्रीणीथ यूयम व्यजने क्रीणीथ यूयम व्यजनम क्रीणीथ यूयम मोदकानि क्रीणीथ यूयम मोदके क्रीणीथ यूयम मोदकम क्रीणीथ यूयम फलानि क्रीणीथ यूयम फले क्रीणीथ यूयम फलम क्रीणीथ पायल सर
कौन आए पलक? पलक अनंतरम अहम फलकानि क्रि यम सर बाकी छे पेलू बोलवर यू छे तो बोल बोल हाँ यूयम बाकी छे यूयम फलकानि क्रीणीतः यूयम फलके क्रीणीतः यूयम फलकम क्रीणीतः यूयम युतकानि क्रीणीतः यूयम युतके क्रीणीतः यूयम युतकम क्रीणीतः यूयम करांशुकानि क्रीणीतः यूयम करांशुके क्रीणीतः यूयम करांशुकम क्रीणीतः यूयम पुस्तकानि क्रीणीतः यूयम पुस्तके क्रीणीतः यूयम पुस्तकम क्रीणीतः यूयम काष्ठानि क्रीणीतः यूयम काष्ठे क्रीणीतः यूयम काष्ठम क्रीणीतः यूयम साधनानि क्रीणीतः यूयम साधने क्रीणीतः यूयम साधनम क्रीणीतः यूयम वातायनानि क्रीणीतः यूयम वातायने क्रीणीतः यूयम वातायनम क्रीणीतः यानम यानानि क्रीणीतः यूयम याने क्रीणीतः यूयम यानानि नायम क्रीणीतः यूयम व्यजनानि क्रीणीतः यूयम व्यजने क्रीणीतः यूयम व्यजनम क्रीणीतः यूयम मोदकानि क्रीणीतः यूयम मोदके क्रीणीतः यूयम मोदकम क्रीणीतः यूयम यूयम फल फले न फलानि क्रीणीतः यूयम फले क्रीणीतः यूयम फला फलम क्रीणीतः बिना पति गुआर सर बती गयू कोई बाकी नहीं रही ना सर कोई ना थी पायल हाँ सर अहम फलकम अनंतरम फलके अनंतरम फलकाने अहम हाँ अहम फलकम क्रीणामि अहम फलके क्रीणामि अहम फलकानि क्रीणामि अहम युतकम क्रीणामि अहम युतके क्रीणामि अहम युतकानि क्रीणामि अहम करांशुकम क्रीणामि अहम करांशुके क्रीणामि अहम करांशुकानि क्रीणामि अहम पुस्तके क्रीणामि अहम पुस्तके न पुस्तकम क्रीणामि अहम पुस्तके क्रीणामि अहम पुस्तकानि क्रीणामि अहम काष्ठम क्रीणामि अहम काष्ठे क्रीणामि अहम काष्ठानि क्रीणामि अहम साधनम क्रीणामि अहम साधने क्रीणामि अहम साधनानि क्रीणामि अहम वातायनम क्रीणामि अहम वातायने क्रीणामि अहम वातायनानि क्रीणामि अहम यानम क्रीणामि अहम याने क्रीणामि अहम यानानि क्रीणामि अहम व्यजनम क्रीणामि अहम व्यजने क्रीणामि अहम व्यजनानि क्रीणामि अहम मोदकम क्रीणामि अहम के क्रीणामि अहम मोदकानि क्रीणामि अहम फलम क्रीणामि अहम फले क्रीणामि अहम फलानि क्रीणामि तेजल अहम फलकम क्रीणामि अहम फलके क्रीणामि अहम फलकानि क्रीणामि अहम युतकम क्रीणामि अहम युतके क्रीणामि अहम युतकानि क्रीणामि अहम करांशुकम क्रीणामि अहम करांशुके क्रीणामि अहम करांशुकानि क्रीणामि अहम पुस्तकम क्रीणामि अहम पुस्तके क्रीणामि अहम पुस्तकम क्रीणामि अहम काष्ठम क्रीणामि अहम काष्ठे क्रीणामि अहम काष्ठकम क्रीणामि अहम साधनम क्रीणामि अहम साधने क्रीणामि अहम साधनम साधनानि क्रीणामि अहम वातायनम क्रीणामि अहम वातायने क्रीणामि अहम वातायनानि क्रीणामि अहम यानम क्रीणामि अहम याने क्रीणामि अहम यानानि क्रीणामि अहम व्यंजनम क्रीणामि अहम व्यजने क्रीणामि अहम व्यजनानि क्रीणामि अहम मोदकम क्रीणामि अहम मोदके क्रीणामि अहम मोदकानि क्रीणामि अहम फलम क्रीणामि अहम फले क्रीणामि अहम फलानि क्रीणामि अहम फलकम क्रीणामि अहम फलके क्रीणामि अहम फलकानि क्रीणामि अहम युतकम क्रीणामि अहम युतके क्रीणामि अहम युतकानि क्रीणामि अहम करांशुकम क्रीणामि अहम करांशुके क्रीणामि अहम करांशुकानि क्रीणामि अहम पुस्तकम क्रीणामि अहम पुस्तके क्रीणामि अहम पुस्तकानि क्रीणामि
अहम काष्ठम क्रीणामि, अहम काष्ठे क्रीणामि, अहम काष्ठ काष्ठानि क्रीणामि, अहम साधनम क्रीणामि, अहम साधने क्रीणामि, अहम साधनानि क्रीणामि, अहम वातायनम क्रीणामि, अहम वातायने क्रीणामि, अहम वातायनानि क्रीणामि, अहम यानम क्रीणामि, अहम याने क्रीणामि, अहम यानानि क्रीणामि, अहम व्यजनम क्रीणामि, अहम व्यजने क्रीणामि, अहम व्यजनानि क्रीणामि, अहम मोदकम क्रीणामि, अहम मोदके क्रीणामि, अहम मोदकानि क्रीणामि, अहम फलम क्रीणामि, अहम फले क्रीणामि, अहम फलानि क्रीणामि। पलक अहम फलकम क्रीणामि, अहम फलके क्रीणामि, अहम फलकानि क्रीणामि, अहम युतकम क्रीणामि, अहम युतके क्रीणामि, अहम युतकानि क्रीणामि, अहम करांशुकम क्रीणामि, अहम करांशुके क्रीणामि, अहम करांशुकानि क्रीणामि, अहम पुस्तकम क्रीणामि, अहम पुस्तके क्रीणामि, अहम पुस्तकानि क्रीणामि, अहम काष्ठम क्रीणामि, अहम काष्ठे क्रीणामि, अहम काष्ठानि क्रीणामि, अहम साधनम क्रीणामि, अहम साधने क्रीणामि, अहम साधनानि क्रीणामि, अहम वातायनम क्रीणामि, अहम वातायने क्रीणामि, अहम वातायनानि क्रीणामि, अहम यानम क्रीणामि, अहम याने क्रीणामि, अहम यानानि क्रीणामि, अहम व्यजनम क्रीणामि, अहम व्यजने क्रीणामि, अहम व्यजनानि क्रीणामि, अहम मोदकम क्रीणामि, अहम मोदके कानि क्रीणामि, अहम फलम क्रीणामि, अहम फले क्रीणामि, अहम फलानि क्रीणामि। हाँ सर। अहम फलकम क्रीणामि, अहम फलके क्रीणामि, अहम फलकानि क्रीणामि, अहम युतकम क्रीणामि, अहम युतके क्रीणामि, अहम युतकानि क्रीणामि, अहम करांशुकम क्रीणामि, अहम करांशुके क्रीणामि, अहम करांशुकानि क्रीणामि, अहम पुस्तकम क्रीणामि, अहम पुस्तके क्रीणामि, अहम पुस्तकानि क्रीणामि, अहम काष्ठम क्रीणामि, अहम काष्ठे क्रीणामि, अहम काष्ठानि क्रीणामि, अहम साधनम क्रीणामि, अहम साधने क्रीणामि क्रीणामि, अहम साधनानि क्रीणामि, अहम वातायनम क्रीणामि, अहम वातायने क्रीणामि, अहम वातायनानि क्रीणामि, अहम याने क्रीणामि, अहम यानम क्रीणामि, अहम याने क्रीणामि, अहम यानानि क्रीणामि, अहम व्यजनम क्रीणामि, अहम व्यजने क्रीणामि, अहम व्यजनानि क्रीणामि, अहम मोदकम क्रीणामि, अहम मोदके क्रीणामि, अहम मोदकानि क्रीणामि, अहम फलम क्रीणामि, अहम फले क्रीणामि, अहम फलानि क्रीणामि। हाँ सर। आवाम फलकम क्रीणी वह, आवाम फलका फलके क्रीणी वह, आवाम फलकानि क्रीणी वह, आवाम युतकम क्रीणी वह, आवाम युतके क्रीणी वह, आवाम युतकानि क्रीणी वह, आवाम करांशुकम क्रीणी वह, आवाम करांशुके क्रीणी वह, आवाम करांशुकानि क्रीणी वह, आवाम पुस्तकम क्रीणी वह, आवाम पुस्तके क्रीणी वह, आवाम पुस्तकानि क्रीणी वह, आवाम काष्ठम क्रीणी वह, आवाम काष्ठे क्रीणी वह, आवाम काष्ठानि क्रीणी वह, आवाम साधनम क्रीणी वह, आवाम साधने क्रीणी वह, आवाम साधने साधनम न साधनानि क्रीणी वह, आवाम वातायनम क्रीणी वह, आवाम वातायने क्रीणी वह, आवाम वातायनानि क्रीणी वह, आवाम यानम क्रीणी वह, आवाम याने क्रीणी वह, आवाम यानानि क्रीणी वह, आवाम व्यजनम क्रीणी वह, आवाम व्यजने क्रीणी वह, आवाम व्यजनानि क्रीणी वह, आवाम मोदकम क्रीणी वह, आवाम मोदके क्रीणी वह, आवाम मोदकानि क्रीणी वह, आवाम फलम क्रीणी वह, आवाम फले क्रीणी वह, आवाम फलानि क्रीणी वह। आवाम फलकम क्रीणी वह, आवाम फलके क्रीणी वह, आवाम फलकानि क्रीणी वह, आवाम युतकम क्रीणी वह, यावाम युतकम युतके क्रीणी वह, यावाम युतकानि क्रीणी वह, आवाम करांशुकम क्रीणी वह, आवाम करांशुके क्रीणी वह, आवाम करांशुकानि क्रीणी वह, आवाम पुस्तकम क्रीणी वह, आवाम पुस्तके क्रीणी वह, आवाम पुस्तकानि क्रीणी वह,
आवाम काष्ठम क्रीणीवः आवाम काष्ठे क्रीणीवः आवाम काष्ठानि क्रीणीवः आवाम साधनम क्रीणीवः आवाम आवाम साधने क्रीणीवः आवाम साधनानि क्रीणीवः आवाम वातायनम क्रीणीमः आवाम वातायने क्रीणीमः क्रीणीवः आवाम वातायनानि क्रीणीवः आवाम यानम क्रीणीवः आवाम याने क्रीणीवः आवाम यानानि क्रीणीवः आवाम व्यजनम क्रीणीवः आवाम व्यजने क्रीणीवः आवाम व्यजनानि क्रीणीवः आवाम मुदकम क्रीणीवः आवाम मुदके क्रीणीवः आवाम मुदकानि क्रीणीवः आवाम फलम क्रीणीवः आवाम फले क्रीणीवः आवाम फलानि क्रीणीवः नरेश आवाम कलकम क्रीणीवः आवाम फलके क्रीणीवः आवाम फलकानि क्रीणीवः आवाम युतकम क्रीणीवः आवाम युतके क्रीणीवः आवाम युतकानि क्रीणीवः आवाम करांशुकम क्रीणीवः आवाम करांशुके क्रीणीवः आवाम करांशुकानि क्रीणीवः आवाम पुस्तकम क्रीणीवः आवाम पुस्तके क्रीणीवः आवाम पुस्तकानि क्रीणीवः आवाम काष्ठम क्रीणीवः आवाम काष्ठे क्रीणीवः आवाम काष्ठानि क्रीणीवः आवाम साधनम क्रीणीवः आवाम साधने क्रीणीवः आवाम साधनानि क्रीणीवः आवाम वातायनम क्रीणीवः आवाम वातायने क्रीणीवः आवाम वातायनानि क्रीणीवः आवाम यानम क्रीणीवः आवाम याने क्रीणीवः आवाम यानानि क्रीणीवः आवाम व्यजनम क्रीणीवः आवाम व्यजने क्रीणीवः आवाम व्यजनानि क्रीणीवः आवाम मोदकम क्रीणीवः आवाम मोदके क्रीणीवः आवाम मोदकानि क्रीणीवः आवाम फलम क्रीणीवः आवाम फले क्रीणीवः आवाम फलानि क्रीणीवः पलक आवाम फलकम क्रीणीवः आवाम फलके क्रीणीवः आवाम फलकानि क्रीणीवः आवाम युतकम क्रीणीवः आवाम युतके क्रीणीवः आवाम युतकानि क्रीणीवः आवाम करांशुकम क्रीणीवः आवाम करांशुके क्रीणीवः आवाम करांशुकानि क्रीणीवः आवाम पुस्तकम क्रीणीवः आवाम पुस्तके क्रीणीवः आवाम पुस्तकानि क्रीणीवः आवाम काष्ठम क्रीणीवः आवाम काष्ठे क्रीणीवः आवाम काष्ठानि क्रीणीवः आवाम साधनम क्रीणीवः आवाम साधने क्रीणीवः आवाम साधनानि क्रीणीवः आवाम वातायनम क्रीणीवः आवाम वातायने क्रीणीवः आवाम वातायनानि क्रीणीवः आवाम याने आवाम यानम क्रीणीवः आवाम याने क्रीणीवः आवाम याने क्रीणीवः आवाम व्यजनम क्रीणीवः आवाम व्यजने क्रीणीवः आवाम व्यजनानि क्रीणीवः आवाम मोदकम क्रीणीवः आवाम मोदके क्रीणीवः आवाम मोदकानि क्रीणीवः आवाम फलम क्रीणीवः आवाम फलके क्रीणीवः आवाम फलानि क्रीणीवः हाँ सर आवाम फलकम क्रीणीवः आवाम फलके क्रीणीवः आवाम फलकानि क्रीणीवः आवाम युतकम क्रीणीवः आवाम युतके क्रीणीवः आवाम युतकानि क्रीणीवः आवाम करांशुकम क्रीणीवः आवाम करांशुके क्रीणीवः आवाम करांशुकानि क्रीणीवः आवाम पुस्तकम क्रीणीवः आवाम पुस्तके क्रीणीवः आवाम पुस्तकानि क्रीणीवः आवाम काष्ठम क्रीणीवः आवाम काष्ठे क्रीणीवः आवाम काष्ठानि क्रीणीवः आवाम साधनम क्रीणीवः आवाम साधने क्रीणीवः आवाम साधनानि क्रीणीवः आवाम वातायनम क्रीणीवः आवाम वातायने क्रीणीवः आवाम वातायनानि क्रीणीवः आवाम यानम क्रीणीवः आवाम याने क्रीणीवः आवाम यानानि क्रीणीवः आवाम व्यजनम क्रीणीवः आवाम व्यजने क्रीणीवः आवाम व्यजनानि क्रीणीवः आवाम मोदकम क्रीणीवः आवाम मोदके क्रीणीवः आवाम मोदकानि क्रीणीवः
आवाम फलम क्रीणीवः आवाम फले क्रीणीवः आवाम फलानी क्रीणीवः। पायल वयम। हाँ सर, वयम फलकम क्रीणीमः वयम फलके क्रीणीमः वयम फलकानि क्रीणीमः वयम युतकम क्रीणीमः वयम युतके क्रीणीमः वयम युतकानि क्रीणीमः वयम करांशुकम क्रीणीमः वयम करांशुके क्रीणीमः वयम करांशुकानि क्रीणीमः वयम पुस्तके पुस्तकम क्रीणीमः वयम पुस्तके क्रीणीमः वयम पुस्तकानि क्रीणीमः वयम काष्ठम क्रीणीमः वयम काष्ठे क्रीणीमः वयम काष्ठानि क्रीणीमः वयम साधनम क्रीणीमः वयम साधने क्रीणीमः वयम साधनानि क्रीणीमः वयम वातायनम क्रीणीमः वयम वातायने क्रीणीमः वयम वातायनानि क्रीणीमः वयम यानम क्रीणीमः वयम याने क्रीणीमः वयम यानानि क्रीणीमः वयम व्यजनम क्रीणीमः वयम व्यजने क्रीणीमः वयम व्यजनानि क्रीणीमः वयम मोदकम क्रीणीमः वयम मोदके क्रीणीमः वयम मोदकानि क्रीणीमः वयम फलम क्रीणीमः वयम फले क्रीणीमः वयम फलानि क्रीणीमः। हाँ सर, वयम फलकम क्रीणीमः वयम फलके क्रीणीमः वयम फलकानि क्रीणीमः वयम युतकम क्रीणीमः वयम युतके क्रीणीमः वयम युतकानि क्रीणीमः वयम करांशुकम क्रीणीमः वयम करांशुके क्रीणीमः वयम करांशुकानि क्रीणीमः वयम पुस्तकम क्रीणीमः वयम पुस्तके क्रीणीमः वयम पुस्तकानि क्रीणीमः वयम काष्ठम क्रीणीमः वयम काष्ठे क्रीणीमः वयम काष्ठानि क्रीणीमः वयम साधनम क्रीणीमः वयम साधने क्रीणीमः वयम साधनानि क्रीणीमः वयम वातायनम क्रीणीमः वयम वातायने क्रीणीमः वयम वातायनानि क्रीणीमः वयम यानम क्रीणीमः वयम याने क्रीणीमः वयम यानानि क्रीणीमः वयम व्यजनम क्रीणीमः वयम व्यजने क्रीणीमः वयम व्यजनानि क्रीणीमः वयम मोदकम क्रीणीमः वयम मोदके क्रीणीमः वयम मोदकानि क्रीणीमः वयम फलम क्रीणीमः वयम फले क्रीणीमः वयम फलानि क्रीणीमः क्रीणीमः। नरेश। वयं फलकं क्रीणीमः वयं फलके क्रीणीमः वयं फलकानि क्रीणीमः वयं युतकं क्रीणीमः वयं युतके क्रीणीमः वयं युतकानि क्रीणीमः वयं करांशुकं क्रीणीमः वयं करांशुके क्रीणीमः वयं करांशुकानि क्रीणीमः वयं पुस्तकं क्रीणीमः वयं पुस्तके क्रीणीमः वयं पुस्तकानि क्रीणीमः वयं काष्ठं क्रीणीमः वयं काष्ठे क्रीणीमः वयं काष्ठानि क्रीणीमः वयं साधनं क्रीणीमः वयं साधने क्रीणीमः वयं साधनानि क्रीणीमः वयं वातायनं क्रीणीमः वयं वातायने क्रीणीमः वयं वातायनानि क्रीणीमः वयं यानं क्रीणीमः वयं याने क्रीणीमः वयं यानानि क्रीणीमः वयं व्यजनं क्रीणीमः वयं व्यजने क्रीणीमः वयं व्यजनानि क्रीणीमः वयं मोदकं क्रीणीमः वयं मोदके क्रीणीमः वयं मोदकानि क्रीणीमः वयं फलं क्रीणीमः वयं फले क्रीणीमः वयं फलानि क्रीणीमः। अलग। वयं फलकं क्रीणीमः वयं फलके क्रीणीमः वयं फलकानि क्रीणीमः वयं युतकं क्रीणीमः वयं युतके क्रीणीमः वयं युतकानि क्रीणीमः वयं करांशुकं क्रीणीमः वयं करांशुके क्रीणीमः वयं करांशुकानि क्रीणीमः वयं पुस्तकं क्रीणीमः वयं पुस्तके क्रीणीमः वयं पुस्तकानि क्रीणीमः वयं काष्ठं क्रीणीमः वयं काष्ठे क्रीणीमः वयं काष्ठानि क्रीणीमः वयं साधनं क्रीणीमः वयं साधने क्रीणीमः वयं साधनानि क्रीणीमः वयं वातायनं क्रीणीमः वयं वातायने क्रीणीमः वयं वातायनानि क्रीणीमः
वयम ज्ञानम क्रीणीमः वयम ज्ञानानि ना वयम ज्ञानम क्रीणीमः वयम ज्ञाने क्रीणीमः वयम ज्ञानानि क्रीणीमः वयम व्यजनम क्रीणीमः वयम व्यजने क्रीणीमः वयम व्यजनानि क्रीणीमः वयम मोदकम क्रीणीमः वयम मोदके क्रीणीमः वयम मोदकानि क्रीणीमः वयम फलम क्रीणीमः वयम फले क्रीणीमः वयम फलानि क्रीणीमः। हाँ सर। वयम फलकम क्रीणीमः वयम फलके क्रीणीमः वयम फलकानि क्रीणीमः वयम युतकम क्रीणीमः वयम युतके क्रीणीमः वयम युतकानि क्रीणीमः वयम करांशुकम क्रीणीमः वयम करांशुके क्रीणीमः वयम करांशुकानि क्रीणीमः वयम पुस्तकम क्रीणीमः वयम पुस्तके क्रीणीमः वयम पुस्तकानि क्रीणीमः वयम काष्ठे क्रीणीमः वयम काष्ठम क्रीणीमः वयम काष्ठे क्रीणीमः वयम काष्ठानि क्रीणीमः वयम साधनम क्रीणीमः वयम साधने क्रीणीमः वयम साधनानि क्रीणीमः वयम वातायनम क्रीणीमः वयम वातायने क्रीणीमः वयम वातायनानि क्रीणीमः वयम यानम क्रीणीमः वयम याने क्रीणीमः वयम यानानि क्रीणीमः वयम व्यजनम क्रीणीमः वयम व्यजने क्रीणीमः वयम व्यजनानि क्रीणीमः वयम मोदकम क्रीणीमः वयम मोदके क्रीणीमः वयम मोदकानि क्रीणीमः वयम फलम क्रीणीमः वयम फले क्रीणीमः वयम फलानि क्रीणीमः। पायल। हाँ सर। रामः फलकं फलके फलकानि। हाँ। रामः फलकं क्रीणाति रामः फलके क्रीणाति रामः फलकानि क्रीणाति रामः युतके युतकं क्रीणाति रामः युतके क्रीणाति रामः युतकानि क्रीणाति रामः करांशुकं क्रीणाति रामः करांशुके क्रीणाति रामः करांशुकानि क्रीणाति रामः पुस्तकं क्रीणाति रामः पुस्तके क्रीणाति रामः पुस्तकानि क्रीणाति रामः काष्ठं क्रीणाति रामः काष्ठे क्रीणाति रामः काष्ठानि क्रीणाति रामः साधनं क्रीणाति रामः साधने क्रीणाति रामः साधनानि क्रीणाति रामः वातायनं क्रीणाति रामः वातायने क्रीणाति रामः वातायनानि क्रीणाति रामः यानं क्रीणाति रामः याने क्रीणाति रामः यानानि क्रीणाति रामः व्यजनं क्रीणाति रामः व्यजने क्रीणाति रामः व्यजनानि क्रीणाति रामः मोदकं क्रीणाति रामः मोदके क्रीणाति रामः मोदकानि क्रीणाति रामः फलं क्रीणाति रामः फलके न फले क्रीणाति रामः फलानि क्रीणाति। रामः फलकं क्रीणाति रामः फलके क्रीणाति रामः फलकानि क्रीणाति रामः युतकं क्रीणाति रामः युतके क्रीणाति रामः युतकानि क्रीणाति रामः करांशुकं क्रीणाति रामः करांशुके क्रीणाति रामः करांशुकानि क्रीणाति रामः पुस्तकं क्रीणाति रामः पुस्तके क्रीणाति रामः पुस्तकानि क्रीणाति रामः काष्ठं क्रीणाति रामः काष्ठे क्रीणाति रामः काष्ठकानि क्रीणाति रामः साधनं क्रीणाति रामः साधने क्रीणाति रामः साधनानि क्रीणाति रामः वातायनं क्रीणाति रामः वातायने क्रीणाति रामः वातायनानि क्रीणाति रामः याने यानं क्रीणाति रामः याने क्रीणाति रामः यानानि क्रीणाति रामः व्यजनं क्रीणाति रामः व्यजने क्रीणाति रामः व्यजनानि क्रीणाति रामः मोदकं क्रीणाति रामः मोदके क्रीणाति रामः मोदकानि क्रीणाति रामः फलं क्रीणाति रामः फले क्रीणाति रामः फलानि क्रीणाति। नरेशः। रामः फलकं क्रीणाति रामः फलके क्रीणाति रामः फलकानि क्रीणाति रामः युतकं क्रीणाति रामः युतके क्रीणाति रामः युतकानि क्रीणाति रामः करांशुकं क्रीणाति रामः करांशुके क्रीणाति रामः करांशुकानि क्रीणाति रामः पुस्तकं क्रीणाति रामः पुस्तके क्रीणाति रामः पुस्तकानि क्रीणाति
रामः काष्ठं क्रीणाति, रामः काष्ठे क्रीणाति, रामः काष्ठानि क्रीणाति, रामः साधनं क्रीणाति, रामः साधने क्रीणाति, रामः साधनानि क्रीणाति, रामः वातायनं क्रीणाति, रामः वातायने क्रीणाति, रामः वातायनानि क्रीणाति, रामः यानं क्रीणाति, रामः याने क्रीणाति, रामः यानानि क्रीणाति, रामः व्यजनं क्रीणाति, रामः व्यजने क्रीणाति, रामः व्यजनानि क्रीणाति, रामः मोदकं क्रीणाति, रामः मोदके क्रीणाति, रामः मोदकानि क्रीणाति, रामः फलं क्रीणाति, रामः फले क्रीणाति, रामः फलानि क्रीणाति। फलक रामः फलकं क्रीणाति, रामः फलके क्रीणाति, रामः फलकानि क्रीणाति, रामः युतकं क्रीणाति, रामः युतके क्रीणाति, रामः युतकानि क्रीणाति, रामः करांशुकं क्रीणाति, रामः करांशुके क्रीणाति, रामः करांशुकानि क्रीणाति, रामः पुस्तकं क्रीणाति, रामः पुस्तके क्रीणाति, रामः पुस्तकानि क्रीणाति, रामः काष्ठः क्रीणाति, न काष्ठः क्रीणा न काष्ठः क्रीणाति, काष्ठं क्रीणाति, राष्ठानि क्रीणाति, रामः साधनं क्रीणाति, रामः साधने क्रीणाति, क्रीणाति, राम वातायनं क्रीणाति, रामः वातायने क्रीणाति, रामः वातायनानि क्रीणाति, रामः यानं क्रीणाति, रामः याने क्रीणाति, रामः यानानि क्रीणाति, क्रीणाति, रामः क्रीणाति, रामः व्यक्रीणाति, रामः मोदकं क्रीणाति, रामः मोदकी क्रीणाति, रामः मोदकानि क्रीणाति, रामः फलं क्रीणाति, रामः फलति, रामः फलानि क्रीणाति। हा सर। रामः फलकं क्रीणाति, रामः फलके क्रीणाति, रामः फलकानि क्रीणाति, रामः युतकं क्रीणाति, रामः युतके क्रीणाति, रामः युतकानि क्रीणाति, रामः करांशुकं क्रीणाति, रामः करांशुके क्रीणाति, रामः करांशुकानि क्रीणाति, रामः पुस्तकं क्रीणाति, रामः पुस्तके क्रीणाति, रामः पुस्तकानि क्रीणाति, रामः काष्ठं क्रीणाति, रामः काष्ठे क्रीणाति, रामः काष्ठानि क्रीणाति, रामः साधनं क्रीणाति, रामः साधने क्रीणाति, रामः साधनानि क्रीणाति, रामः वातायनं क्रीणाति, रामः वातायने क्रीणाति, रामः वातायनानि क्रीणाति, रामः यानं क्रीणाति, रामः याने क्रीणाति, रामः यानानि क्रीणाति, रामः व्यजनं क्रीणाति, रामः व्यजने क्रीणाति, रामः व्यजनानि क्रीणाति, रामः मोदकं क्रीणाति, रामः मोदके क्रीणाति, रामः मोदकानि क्रीणाति, रामः फलं क्रीणाति, रामः फले क्रीणाति, रामः फलानि क्रीणाति। पायल रामौ। हा सर। रामौ फलकं क्रीणीतः, रामौ फलके क्रीणीतः, रामौ फलकानि क्रीणीतः, रामौ युतकं क्रीणीतः, रामौ युतके क्रीणीतः, रामौ युतकानि क्रीणीतः, रामौ करांशुकं क्रीणीतः, रामौ करांशुके क्रीणीतः, रामौ करांशुकानि क्रीणीतः, रामौ पुस्तकं क्रीणीतः, रामौ पुस्तके क्रीणीतः, रामौ पुस्तकानि क्रीणीतः, रामौ काष्ठं क्रीणीतः, रामौ काष्ठे क्रीणीतः, रामौ काष्ठानि क्रीणीतः, रामौ साधनं क्रीणीतः, रामौ साधने क्रीणीतः, रामौ साधनानि क्रीणीतः, रामौ वातायनं क्रीणीतः, रामौ वातायने क्रीणीतः, रामौ वातायनानि क्रीणीतः, रामौ यानं क्रीणीतः, रामौ याने क्रीणीतः, रामौ यानानि क्रीणीतः, रामौ व्यजनं क्रीणीतः, रामौ व्यजने क्रीणीतः, रामौ व्यजनानि क्रीणीतः, रामौ मोदकं क्रीणीतः, रामौ मोदके क्रीणीतः, रामौ मोदकानि क्रीणीतः, रामौ फलं क्रीणीतः, रामौ फले क्रीणीतः, रामौ फलकानि क्रीणी न फलानि क्रीणीतः। सेजल।
रामो फलकम क्रीणीतः रामो फलक फलके क्रीणीतः रामो फलकानि क्रीणीतः रामो युतकम क्रीणीतः रामो युतके क्रीणीतः रामो युतकानि क्रीणीतः रामो करंशुकम क्रीणीतः रामो करंशुके क्रीणीतः रामो करंशुकानि क्रीणीतः रामो पुस्तकम क्रीणीतः रामो पुस्तके क्रीणीतः रामो पुस्तकानि क्रीणीतः रामो काष्ठम क्रीणीतः रामो काष्ठे क्रीणीतः रामो काष्ठानि क्रीणीतः रामो साधनम क्रीणीतः रामो साधने क्रीणीतः रामो साधनानि क्रीणीतः रामो वातायनम क्रीणीतः रामो वातायने क्रीणीतः रामो वातायनानि क्रीणीतः रामो यानम क्रीणीतः रामो याने क्रीणीतः रामो यानानि क्रीणीतः रामो व्यजनम क्रीणीतः रामो व्यजने क्रीणीतः रामो व्यजनानि क्रीणीतः रामो मोदकम क्रीणीतः रामो मोदके क्रीणीतः रामो मोदकानि क्रीणीतः रामो फलम क्रीणीतः रामो फले क्रीणीतः रामो फलानि क्रीणीतः नरेशः रामो फलकम क्रीणीतः रामो फलके क्रीणीतः रामो फलकानि क्रीणीतः रामौ युतकं क्रीणीतः रामौ युतके क्रीणीतः रामौ युतकानि क्रीणीतः रामौ करांशुकं क्रीणीतः रामौ करांशुके क्रीणीतः रामौ करांशुकानि क्रीणीतः रामौ पुस्तकं क्रीणीतः रामौ पुस्तके क्रीणीतः रामौ पुस्तकानि क्रीणीतः रामौ काष्ठं क्रीणीतः रामौ काष्ठे क्रीणीतः रामौ काष्ठानि क्रीणीतः रामौ साधनं क्रीणीतः रामौ साधने क्रीणीतः रामौ साधनानि क्रीणीतः रामौ वातायनं क्रीणीतः रामौ वातायने क्रीणीतः रामौ वातायनानि क्रीणीतः रामौ यानं क्रीणीतः रामौ याने क्रीणीतः रामौ यानानि क्रीणीतः रामौ व्यजनं क्रीणीतः रामौ व्यजने क्रीणीतः रामौ व्यजनानि क्रीणीतः रामौ मोदकं क्रीणीतः रामौ मोदके क्रीणीतः रामौ मोदकानि क्रीणीतः रामौ फलं क्रीणीतः रामौ फलानि क्रीणीतः रामौ फलं क्रीणीतः रामौ फले क्रीणीतः रामौ फलानि क्रीणीतः अलग रामौ फलकं क्रीणीतः रामौ फलके क्रीणीतः रामौ फलकानि क्रीणीतः रामौ युतकं क्रीणीतः रामौ युतके क्रीणीतः रामौ युतकानि क्रीणीतः रामौ करांशुकं क्रीणीतः रामौ करांशुके क्रीणीतः रामौ करांशुकानि क्रीणीतः रामौ पुस्तकं क्रीणीतः रामौ पुस्तके क्रीणीतः रामौ पुस्तकानि क्रीणीतः रामौ काष्ठं क्रीणीतः रामौ काष्ठे क्रीणीतः रामौ काष्ठं नाकाष्ठानि क्रीणीतः साधनं क्रीणीतः रामौ साधने क्रीणीतः रामौ साधनानि क्रीणीतः रामौ वातायनं क्रीणीतः रामौ वातायने क्रीणीतः रामौ वातायनानि क्रीणीतः रामौ यानं क्रीणीतः रामौ यानानि क्रीणीतः रामौ यानानि क्रीणीतः रामौ व्यजनं क्रीणीतः रामौ व्यजने क्रीणीतः रामौ व्यजनानि क्रीणीतः रामौ मोदकं क्रीणीतः रामौ मोदके क्रीणीतः रामौ मोदकानि क्रीणीतः रामौ फलं क्रीणीतः रामौ फले क्रीणीतः रामौ फलानि क्रीणीतः हा सर रामौ फलकं क्रीणीतः रामौ फलके क्रीणीतः रामौ फलकानि क्रीणीतः रामौ युतकं क्रीणीतः रामौ युतके क्रीणीतः रामौ युतकानि क्रीणीतः रामौ करांशुकं क्रीणीतः रामौ करांशुकं क्रीणीतः रामौ करांशुके क्रीणीतः रामौ करांशुकानि क्रीणीतः रामौ पुस्तकं क्रीणीतः रामौ पुस्तके क्रीणीतः रामौ पुस्तकानि क्रीणीतः रामौ काष्ठं क्रीणीतः रामौ काष्ठे क्रीणीतः रामौ काष्ठानि क्रीणीतः रामौ साधनं क्रीणीतः रामौ साधने क्रीणीतः रामौ साधनानि क्रीणीतः रामौ वातायनं क्रीणीतः
रामौ वातायने क्रीणीतः रामौ वातायनानि क्रीणीतः रामौ यानं क्रीणीतः रामौ याने क्रीणीतः रामौ यानानि क्रीणीतः रामौ व्यजनं क्रीणीतः रामौ व्यजने क्रीणीतः रामौ व्यजनानि क्रीणीतः रामौ मोदकं क्रीणीतः रामौ मोदके क्रीणीतः रामौ मोदकानि क्रीणीतः रामौ फलकं क्रीणीतः रामौ फलके क्रीणीतः सर रामौ फलं क्रीणीतः रामौ फले क्रीणीतः रामौ फलानि क्रीणीतः अयल रामः हाँ सर रामः फलकं रामः फलकं क्रीणन्ति रामः फलके क्रीणन्ति रामः फलकानि क्रीणन्ति रामः युतकं क्रीणन्ति रामः युतके क्रीणन्ति रामः युतकानि क्रीणन्ति रामः करांशुकं क्रीणन्ति रामः करांशुके क्रीणन्ति रामः करांशुकानि क्रीणन्ति रामः पुस्तकं क्रीणन्ति रामः पुस्तके क्रीणन्ति रामः पुस्तकानि क्रीणन्ति रामः काष्ठं क्रीणन्ति रामः काष्ठे क्रीणन्ति रामः काष्ठानि क्रीणन्ति रामः साधनं क्रीणन्ति रामः साधने क्रीणन्ति रामः साधनानि क्रीणन्ति रामः वातायनं क्रीणन्ति रामः वातायने क्रीणन्ति रामः वातायनानि क्रीणन्ति रामः यानं क्रीणन्ति रामः याने क्रीणन्ति रामः यानानि क्रीणन्ति रामः व्यजनं क्रीणन्ति रामः व्यजने क्रीणन्ति रामः व्यजनानि क्रीणन्ति रामः मोदकं क्रीणन्ति रामः मोदके क्रीणन्ति रामः मोदकानि क्रीणन्ति रामः फलं क्रीणन्ति रामः फले क्रीणन्ति रामः फलानि क्रीणन्ति नरेश असेजल रामः फलकं क्रीणन्ति रामः फलके क्रीणन्ति रामः फलकानि क्रीणन्ति रामः युतकं क्रीणन्ति रामः युतके क्रीणन्ति रामः युतकं युतकानि क्रीणन्ति रामः करञ्चुकं क्रीणन्ति रामः करञ्चुके क्रीणन्ति रामः करञ्चुकानि क्रीणन्ति रामः पुस्तकं क्रीणन्ति रामः पुस्तके क्रीणन्ति रामः पुस्तकानि क्रीणन्ति रामः काष्ठं क्रीणन्ति रामः काष्ठे क्रीणन्ति रामः काष्ठानि क्रीणन्ति रामः साधनं क्रीणन्ति रामः साधने क्रीणन्ति रामः साधनानि क्रीणन्ति रामः वातायनं क्रीणन्ति रामः वातायने क्रीणन्ति रामः वातायनानि क्रीणन्ति रामः यानं क्रीणन्ति यानं क्रीणन्ति रामः याने क्रीणन्ति रामः यानानि क्रीणन्ति रामः व्यजनं क्रीणन्ति रामः व्यजने क्रीणन्ति रामः व्यजनानि क्रीणन्ति रामः मोदकं क्रीणन्ति रामः मोदके क्रीणन्ति रामः मोदकानि क्रीणन्ति रामः फलं क्रीणन्ति रामः फले क्रीणन्ति रामः फलानि क्रीणन्ति नरेशः रामः फलकं क्रीणन्ति रामः फलके क्रीणन्ति रामः फलकानि क्रीणन्ति रामः युतकं क्रीणन्ति रामः युतके क्रीणन्ति रामः युतकानि क्रीणन्ति रामः करांशुकं क्रीणन्ति रामः करांशुके क्रीणन्ति रामः करांशुकानि क्रीणन्ति रामः पुस्तकं क्रीणन्ति रामः पुस्तके क्रीणन्ति रामः पुस्तकानि क्रीणन्ति रामः काष्ठं क्रीणन्ति रामः काष्ठे क्रीणन्ति रामः काष्ठानि क्रीणन्ति रामः साधनं क्रीणन्ति रामः साधने क्रीणन्ति रामः साधनानि क्रीणन्ति रामः वातायनं क्रीणन्ति रामः वातायने क्रीणन्ति रामः वातायनानि क्रीणन्ति रामः यानं क्रीणन्ति रामः याने क्रीणन्ति रामः यानानि क्रीणन्ति रामः व्यजनं क्रीणन्ति रामः व्यजने क्रीणन्ति रामः व्यजनानि क्रीणन्ति रामः मोदकं क्रीणन्ति रामः मोदके क्रीणन्ति रामः मोदकानि क्रीणन्ति रामः फलं क्रीणन्ति रामः फले क्रीणन्ति रामः फलानि क्रीणन्ति पीना अरे कौन पीना ने पलक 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 फलकं क्रीणन्ति रामः फलके क्रीणन्ति रामः फलकानि क्रीणन्ति रामः युतकं क्रीणन्ति रामः युतके क्रीणन्ति रामः युतकानि क्रीणन्ति रामः करांशुकं क्रीणन्ति रामः करांशुके क्रीणन्ति
रामः करञ्चुकानि क्रीणन्ति रामः पुस्तकं क्रीणन्ति रामः पुस्तके क्रीणन्ति रामः पुस्तकं पुनः पुस्तकानि क्रीणन्ति रामः काष्ठं क्रीणन्ति रामः काष्ठे क्रीणन्ति रामः काष्ठानि क्रीणन्ति रामः साधनं क्रीणन्ति रामः साधने क्रीणन्ति रामः साधनानि क्रीणन्ति रामः वातायनं क्रीणन्ति रामः वातायने क्रीणन्ति रामः वातायनानि क्रीणन्ति रामः यानं क्रीणन्ति रामः याने क्रीणन्ति रामः यानानि क्रीणन्ति रामः व्यजनं क्रीणन्ति रामः व्यजने क्रीणन्ति रामः व्यजनानि क्रीणन्ति रामः मोदकं क्रीणन्ति रामः मोदके क्रीणन्ति रामः मोदकानि क्रीणन्ति रामः फलं क्रीणन्ति रामः फले क्रीणन्ति रामः फलानि क्रीणन्ति हा सर रामः फलकं क्रीणन्ति रामः फलके क्रीणन्ति रामः फलकानि क्रीणन्ति रामः युतकं क्रीणन्ति रामः युतके क्रीणन्ति रामः युतकानि क्रीणन्ति रामः करांशुकं क्रीणन्ति रामः करांशुके क्रीणन्ति रामः करांशुकानि क्रीणन्ति रामः पुस्तकं क्रीणन्ति रामः पुस्तके क्रीणन्ति रामः पुस्तकानि क्रीणन्ति रामः काष्ठं क्रीणन्ति रामः काष्ठे क्रीणन्ति रामः काष्ठानि क्रीणन्ति रामः साधनं क्रीणन्ति रामः साधने क्रीणन्ति रामः साधनानि क्रीणन्ति रामः वातायनं क्रीणन्ति रामः वातायने क्रीणन्ति रामः वातायनानि क्रीणन्ति रामः यानं क्रीणन्ति रामः याने क्रीणन्ति रामः यानानि क्रीणन्ति रामः व्यजनं क्रीणन्ति रामः व्यजने क्रीणन्ति रामः व्यजनानि क्रीणन्ति रामः मोदकं क्रीणन्ति रामः मोदके क्रीणन्ति रामः मोदकानि क्रीणन्ति रामः फलं क्रीणन्ति रामः फले क्रीणन्ति रामः फलानि क्रीणन्ति पीना कौन आए पीना बोले हाँ सर बोली गई हूँ हाँ पछी अपनी पास बे शब्दों पड़ा छे एक आकारण स्त्रीलिंग अने एक दीर्घकारण स्त्रीलिंग पायल हाँ सर बालिका हाँ बालिका फलकम क्रीणाती बालिका फलके क्रीणाती बालिका फलकानि क्रीणाती बालिका युतकम क्रीणाती बालिका युतके क्रीणाती बालिका युतकानि क्रीणाती बालिका करांशुकम क्रीणाती बालिका करांशुके क्रीणाती बालिका करांशुकानि क्रीणाती बालिका पुस्तकम क्रीणाती बालिका पुस्तके क्रीणाती बालिका पुस्तकानि क्रीणाती बालिका काष्ठं क्रीणाति बालिका काष्ठे क्रीणाति बालिका काष्ठानि क्रीणाति बालिका साधनं क्रीणाति बालिका साधने क्रीणाति बालिका साधनानि क्रीणाति बालिका वातायनं क्रीणाति बालिका वातायने क्रीणाति बालिका वातायनानि क्रीणाति बालिका यानं क्रीणाति बालिका याने क्रीणाति बालिका यानानि क्रीणाति बालिका व्यजनं क्रीणाति बालिका व्यजने क्रीणाति बालिका व्यजनं क्रीणाति बालिका मोदकं क्रीणाति बालिका मोदके क्रीणाति बालिका मोदकानि क्रीणाति बालिका फलं क्रीणाति बालिका फले क्रीणाति बालिका फलानि क्रीणाति बालिका फलकं क्रीणाति बालिका फलके क्रीणाति बालिका फलकानि क्रीणाति बालिका युतकं क्रीणाति बालिका युतके क्रीणाति बालिका युतकानि क्रीणाति बालिका करंशुकं क्रीणाति बालिका करंशुके क्रीणाति बालिका करंशुकानि क्रीणाति बालिका पुस्तकं क्रीणाति बालिका पुस्तके क्रीणाति बालिका पुस्तकानि क्रीणाति बालिका काष्ठं क्रीणाति बालिका काष्ठे क्रीणाति बालिका काष्ठानि क्रीणाति बालिका साधनं क्रीणाति बालिका साधने क्रीणाति बालिका साधनानि क्रीणाति बालिका वातायनं क्रीणाति बालिका वातायने क्रीणाति बालिका वातायनानि क्रीणाति बालिका यानं क्रीणाति बालिका याने क्रीणाति बालिका यानानि क्रीणाति बालिका व्यजनं क्रीणाति बालिका व्यजने क्रीणाति बालिका व्यजनानि क्रीणाति बालिका मोदकं क्रीणाति बालिका मोदके क्रीणाति बालिका मोदकानि क्रीणाति बालिका फलं क्रीणाति बालिका फले क्रीणाति बालिका फलानि क्रीणाति नरेश
बालिका फलकम क्रीणाति बालिका फलके क्रीणाति बालिका फलकानि क्रीणाति बालिका युतकम क्रीणाति बालिका युतके क्रीणाति बालिका युतकानि क्रीणाति बालिका क्रांशुकम क्रीणाति बालिका क्रांशुके क्रीणाति बालिका क्रांशुकानि क्रीणाति बालिका पुस्तकम क्रीणाति बालिका पुस्तके क्रीणाति बालिका पुस्तकानि क्रीणाति बालिका काष्ठम क्रीणाति बालिका काष्ठे क्रीणाति बालिका काष्ठानि क्रीणाति बालिका साधनम क्रीणाति बालिका साधने क्रीणाति बालिका साधनानि क्रीणाति बालिका वातायनम क्रीणाति बालिका वातायने क्रीणाति बालिका वातायनानि क्रीणाति बालिका यानम क्रीणाति बालिका याने क्रीणाति बालिका यानानि क्रीणाति बालिका व्यजनम क्रीणाति बालिका व्यजने क्रीणाति बालिका व्यजनानि क्रीणाति बालिका मोदकम क्रीणाति बालिका मोदके क्रीणाति बालिका मोदकानि क्रीणाति बालिका फलम क्रीणाति बालिका फले क्रीणाति बालिका फलानि क्रीणाति। पलक। हाँ सर। वदतु। बालिका फलकम क्रीणाति बालिका फलके क्रीणाति बालिका फलकानि क्रीणाति बालिका युतकम क्रीणाति बालिका युतके क्रीणाति बालिका युतकानि क्रीणाति बालिका करांशुकम क्रीणाति बालिका करांशुके क्रीणाति बालिका करांशुक न बालिका करांशुकानि क्रीणाति बालिका पुस्तकम क्रीणाति बालिका पुस्तके क्रीणाति बालिका पुस्तकानि क्रीणाति बालिका काष्ठम क्रीणाति बालिका काष्ठे क्रीणाति बालिका काष्ठानि क्रीणाति बालिका साधनम क्रीणाति बालिका साधने क्रीणाति बालिका साधनानि क्रीणाति बालिका वातायनम क्रीणाति बालिका वातायने क्रीणाति बालिका वातायनानि क्रीणाति बालिका यानम क्रीणाति बालिका याने क्रीणाति बालिका यानानि क्रीणाति बालिका व्यजनम क्रीणाति बालिका व्यजने क्रीणाति बालिका व्यजनानि क्रीणाति बालिका मोदकम क्रीणाति बालिका मोदके क्रीणाति बालिका मोदकानि क्रीणाति बालिका फलम क्रीणाति बालिका फले क्रीणाति बालिका फलानि क्रीणाति। कम क्रीणाति बालिका फलके क्रीणाति बालिका फलकानि क्रीणाति बालिका युतकम क्रीणाति बालिका युतके क्रीणाति बालिका युतकानि क्रीणाति बालिका करांशुकम क्रीणाति बालिका करांशुके क्रीणाति बालिका करांशुकानि क्रीणाति बालिका पुस्तकम क्रीणाति बालिका पुस्तके क्रीणाति बालिका पुस्तकानि क्रीणाति बालिका काष्ठम क्रीणाति बालिका काष्ठे क्रीणाति बालिका काष्ठानि क्रीणाति बालिका साधनम क्रीणाति बालिका साधने क्रीणाति बालिका साधनानि क्रीणाति बालिका वातायनम क्रीणाति बालिका वातायने क्रीणाति बालिका वातायनानि क्रीणाति बालिका यानम क्रीणाति बालिका याने क्रीणाति बालिका यानानि क्रीणाति बालिका व्यजनम क्रीणाति बालिका व्यजने क्रीणाति बालिका व्यजनानि क्रीणाति बालिका मोदकम क्रीणाति बालिका मोदके क्रीणाति बालिका मोदकानि क्रीणाति बालिका फलम क्रीणाति बालिका फले क्रीणाति बालिका फलकानि क्रीणाति। मुख दर्शनम करो तू। पायल पीना पलक नरेशः सेजल। तो लाइट नहीं। पीना ने। हाँ सर। नरेशः। આપણો સંઘ કાશીએ પહોંચશે સેજલ, ફાયદો થાય એમ લાગે છે? હા સર।
नरेश नरेश हाँ साहेब फायदा था एम लागे छे। हाँ थशन साहेब फायदा परिवर्तन आवे छे कई तमारा मा? हाँ ख्याल आवे साहेब बहु एक वचन द्वि वचन बहुवचन ने अस्ति कश्चित् वाक् विशेषः। वारंवार बोलिया ने એટલે ખ્યાલ આવે સાહેબ બરાબર છે। કરણ સુખ નો શું અર્થ થાય સાહેબ કરણ સુખ જબ્બો જબ્બો અને આ કલકમ બોર્ડ બ્લેક બોર્ડ કલકમ વ્હાઇટ બોર્ડ બ્લેક બોર્ડ હા કાળું હા પાટી। કૃષ્ણ ફલક ને કી કારું પાટી બરાબર પૂછી લેવું વચ્ચે ના ખબર પડે હવે। જી સાહેબ હા એટલે ખ્યાલ નતો ગઈકાલે નતો ને એટલે સ્વઃ સ્વઃ હજી આપણે આમાં બાકી રહી ગયું છે। આમાં બારી કહા રહી ગયું, પછી એસા સહ તવતે અનંતરમ નારી નાર્યો નાર્યઃ પછી આગળ જઈશું। જેટલી પ્રેક્ટિસ વધશે ને એટલું ફાયદો થશે, પછી આ ઓટોમેટિક તમારા મગજમાં બેસી જશે કે આ અનુવાદ છે। બીજું કરતા પછી, કરતા એટલે પ્રથમા વિભક્તિ, કરતા એટલે પ્રથમા વિભક્તિ, કરતા પછી એ કરતાએ આ જગતમાં બીજું કાર્ય શું કરશે? કરતાએ તરત જ કર્મ કરશે, કોઈ પણ જન્મે ને એટલે કે કરતા થઈ ગયો, પણ એ જન્મ્યા પછી પ્રવૃત્તિ તો કરશે ને કઈ? બાળક હોય તો શું કરવા માંડશે? રડવા માંડશે, તો એ શું કરે છે? કર્મ કરે છે, બરાબર છે? અને રડ્યા પછી ખાવાનું માંગશે કે જે કઈ કોઈ પણ। તો આપણે કઈ જગતમાં જે કઈ કર્મ કરીએ છીએ આપણે કરતા છીએ, કરતા પછી જે કઈ કરીશું આપણે એ બધું કર્મમાં આવી જશે। કર્મમાં આવશે એટલે ક્યાં આવશે? દ્વિતીય વિભક્તિમાં આવશે, જે આપણે કરી રહ્યા છીએ તે। આપણે બધું જે કઈ કાર્ય કરી રહ્યા છીએ ઉઠીને ઊંઘીએ ત્યાં સુધીનું, એ બધું શામાં આવશે? કર્મમાં આવશે, કર્મની દ્વિતીય, બરાબર? એમ કરતા કરતા પછી સાધન, સંપ્રદાન, અપાદાન, સંબંધ, અધિકરણ અને સંબોધન, બરાબર? અત્યારે હજી આપણે કર્મમાં છીએ, દ્વિતીય વિભક્તિમાં છીએ। ઓકે, શુભરાત્રિ પીના। શુભ રાત્રિ છે હા, વહેલા આવો તો વધારે સારું, મારે હજી જમવાનું હવે થશે તમારું આ પતાવ્યા પછી। વહેલું લેક્ચર વહેલું પતાવે એટલું આ વહેલું પતે। ઓકે, પુનઃ શુભરાત્રિ, શુભ રાત્રિ શુભ રાત્રિ શુભ રાત્રિ રાત્રિ